अमृतत्वस्येषानः यदन्नेनातिरोहति एतावानस्य महिमा अतो ध्यायागुश्च पूरुषः पादोऽस्य विश्वाभूतानि त्रपादस्यामृतं दिवि त्रपादोर्भवदैत्पुरुषः पादोऽस्यः भवात् पुनः ततो विश्वं यक्रामतो सासनानसनेऽभि तस्मात् विराटजायत विराजो अधिपूरुषः स चातोर्चरिष्यत पश्चाद्भूमिमथो पुरः यत्पुरुषेण हविषा देवा यज्ञमतन्वत वसन्तोऽस्यासीदाध्यं ग्रीष्मयद्मत्सरद्दभिः सप्तास्यासन्परिधयः त्रिसप्तशमिधः कृताः देवा यज्ञं तन्वानाः अभद्रं पुरुषं वसुं तं यज्ञं बर्हिषि प्रोक्षन् पुरुषं जातमग्रतः तेन देवा यजन्त साध्यार्षयश्चये तस्माज्ञात् सर्वतः संवृतं वृषदा